श्रीसूर्यकवचं गृणीर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालिनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्येते शूरराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं
घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गृणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्येते शूरराजेति मित्रेति सुमनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा स घृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु
सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्ये ते शूरराजेति मित्रे ते सुमनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम्
आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत् सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्ये ते शूरराजेति मित्रे ते सुमनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे
श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत्सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्ये ते शूरराजेति मित्रे तेषु मनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः
नासिकां चात्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत्सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्ये ते शूरराजेति मित्रे तेषु मनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु। श्रीसूर्यकवचं घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां चात्रयी पातु
पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णांशु रधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावशुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुक्षिं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालीनाभिं मे कटिं पात्वमरार्गणीः ऊरू पातु गृहपतिः जानुनी पातु षड्वगः जङ्घे धामनिधिः पातु गुल्फौ पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इति फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत्सुधीः सदीर्घायुः सदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रयीशी सूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्पराः दारिद्र्यं चैव दौर्भाग्यं मारकस्तु हि दह्यते शूर्ये ते शूरराजेति मित्रे तेषु मनास्मरन् पुमान्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणांशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि क्षेत्तुं किं न तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनीः सुखस्वपे यदा शूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा साघृणिः सूर्य आदित्यस्तपनः सविता रविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुहरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वर्गः तत्सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां या इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्यविरचितं श्रीसूर्यकवचं श्रीसूर्यनारायणार्पणमस्तु।